नाम वाला तुम्ही राहू इंद्रो बृहद्ब्रह्मः नमो ब्रह्मणे नमस्ते वाय सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 नारायणाय नमः माधवाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णदेवाय छन्दः तेषां प्राणायामि योगः ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ नरः ॐ तपः ॐ सत् प्राप्त्यर्थं प्राप्ति अर्थं श्री परमेश्वर प्रीत्यर्थं अद्य दिने पार्थिव करिष्ये